ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि। ज्ञानं कर्म च कर्ता च तिथैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्नुतान्यपि।